दे देवकाली कलिकर्म विनाश्यन्ति वन्दारु संहतिषूश्वरं विकाशयन्ति ज्ञानामृतानि हृदये परिवाहयन्ति एतावगीतपदपङ्कज मत्सयन्ति दे देवकाली कुलकीर्तिमुदञ्चयन्ति दीक्षु प्रतापपडलीमवदंसयन्ति विद्या परिष्कृति सनानविमुखयन्ति ये सदैव भवतीमधिवासयन्ति दे देवकाली भुवनानि वशं नयन्ति विष्टं नृपेन्द्र मुकुटेषु निवेशयन्ति दुःखान्तकारपटलानि विभाटयन्ति ये द्वामुदार करुणामसृणां श्रयन्ति दे देवकाली कवितामृतमूर्जयन्ति संसत्सुवाद निपुणानपि दर्शयन्ति कामादिकर्ष रिपु प्रपङ्करायन्ति ये तावक स्मरण सौभगमार्जयन्ति दे देवकाली कलिसम्पतमर्तयन्ति दुर्वासनान्ततमसानि विमर्तयन्ति सौभाग्यसारिणी जगन्ति पवित्रयन्ति ये श्रीमतीं हृदयवेश्मनि चित्रयन्ति दे देवकाली सुख सूक्ष्मित प्रदायन्ति विद्याकलापकृषिमण्डलां प्रयन्ति देशान्तरेषु सरिदानि विशेषयन्ति ये शर्म तावतमनाम निरूपयन्ति दे देवकाली कुकृदानि निकृन्दयन्ति संसारदुःखनिकटानि विपञ्चयन्ति शान्तिं परामदिमनः परिसारयन्ति ये वदवक्तक्तामृतरसायन सददं दयन्ति ते नूत्नेन्दीवरापे भवभयजलधिं शीघ्रमुल्लङ्घयन्ति प्रथमास्वर्णवर्णे निखिलसूक कलोल्लास मासातयन्ति पुल्लन्मल्लीमतल्ली प्रतिपट सूषमे हर्षुमुक्तर्शयन्ति श्रीमातः सततं ये तव भजनिविधौ सिद्धमायोजयन्ति अयोध्याप्रान्तवासिन्या सुदर्शन कृतस्थिते देवकाल्या स्तोत्रमेतत् पठदां कडदां शिवम् इति श्रीदुर्गाप्रसाद विवेद विरसिदं देवकाल्यष्टकम् अथवा देवकाली महिमा स्तोत्रं सम्पूर्णम्।